हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः शम्यन्तु त्वा द्विपदाज्याश्चतुःपदास्त्रिपदाज्याश्च खट्पदाः विच्छन्दाज्याश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्था मनुदृश्यधीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति तदुसुप्तस्य तथैवैति दूरं गमञ्ज्योतिघाञ्ज्योतिरेकन् तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिणो जज्ञे कृण्वन्ति विदधे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुङ्गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारधिरश्वानिव जन्मनुख्यान्ये नीयतेभिषुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीरेखापुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वा त्यतिष्ठदशाङ्गुलं
पुरुष एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्यैशानो जदन्नि नातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोस्य विश्वाभूता नित्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयेत् पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्साशना न शने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः सम्भृतं प्रीखदाज्यं पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जी तस्मादज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्तजीकीचो भयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः तञ्जज्ञं बरेहि क्षिप्रौक्षन् पुरुषं जातमग्रतः तेन देवा आयजन्त साध्या ह्रीखयश्च यत्पुरुषं व्यददुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैष्यः पद्भ्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण विखादेवा जज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीक्म इद्मः शरद्धविः सप्तास्या सन्परिधयस्त्रिः सप्तसमिधः कृताः देवा जज्ञन्तन्वाना अबध्नन् पुरुषं पशुं जज्ञेन जज्ञमयजन्त देवा स्तानि धर्माणि प्रथमान्यासन्
तिहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः संभृतः पृथिवीरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमा जानमग्रे वेदाहमेतं पुरुखं महान्तमा दित्यवर्णन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्महे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातं इष्णन्निखाणामुम इखाण सर्वलोकं इखाण हरिः ॐ आशुः शीसानो बृखभो न भीमो घनाघनः क्षोभणश्चरेखणीनां संक्रन्दनो निमिक एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेनानिमिखेण जिष्णुना युत्कारेण दुश्चवनेन जिष्णुना तदीन्द्रेण जयत तत्सहध्वंजुधो नर ईखुहस्तेन वृष्णा स ईखुहस्तैः सनिखङ्गिभिर्वशी सगुंस्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपावा उत्सर्द्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्रा अपबाधो
प्रभञ्जन्सेनाः प्रमृणो जुधा जयन्नस्मा कमीध्यवीतारथानां बलविद्यायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्त्वासहोजाजै त्रमीन्द्ररथमा तिष्ठ गोवीत गोत्रभिदं गोविदं वज्रबाहुन् जयन्तमद्म प्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रभध्वम् अभिगोत्राणि सहसागा हेमानोदयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रेतना खाडयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नीता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंशर्ध उग्रम् महामनसां भुवनच्यवानाङ्गोखो देवानां जयतामुदस्थात् उद्धरेखयमघवन्ना युधान्युत्सत्त्वनां मामकानां मनागुंसि उद्वृत्रहन्वाजीनां वाजीना न्युद्रधानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुध्वजी ख्वस्माकञ्जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवीखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेः अभिप्रेहि निर्दह ऋत्सु शोकैरन्धे नामित्रास्तमसा सचन्ताम् अवसृष्टा परा पतशरब्
ब्रह्म सगुंषीति गच्छामित्रान् प्रपद्यस्व मीखाङ्कञ्चनोच्छिकः प्रीता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो ना धिख्याजथा सथ असौ ज्यासीना मरुतः परीखामभ्येति न ओजसा स्पर्धमाना ताङ्गूहततमसा पव्रतीन जथामि अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते बर्मणा छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ति क्रीणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ बिभ्राड्बृहत्पिबतु सौम्यं मध्वायुर्ददद्यज्ञपदा वविहृतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भूरण्यन् तञ्जना अनु त्वं वरुण पश्यसि देव्या वद्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वा यज्ञगुंसमञ्जाति तं प्रत्नथायं वेनश्चित्रं देवानाम् तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठतातिम्बरेः खदग्गुं स्वर्विदं प्रचीचीनं वृजनन्दो हसि धुनिमाशुञ्जयन्तमनुया सुवर्धसि अयं वेनश्चोदयत्पृश्निगर्भा ज्योतिर्जरायुरजसो विमाने
इममपागुंसङ्गमे सूर्यस्य शीशु न विप्रा मतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्निः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थूकश्च आन ईडाभिर्विदते सुषस्ति विश्वानरः सविता देव एतु अपि जथा जुवानो मत्स्यधानो विश्वं जगदभिपित्वे मनीखा जदद्य कच्च वृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वशे तारणिर्विश्वदर्शतो ज्योतिक्रीडसि सूर्य विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्बिततगुं संजभार जदीदयुक्तः हरितः सधस्तादाद्रात्रीवा सस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्थि अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति वन्महा असि सूर्यबडादित्यमहा असि महस्ति सतो महिमापनस्यति धादेवमहा असि वट्सूर्यस्रवसा महा असि सत्रादेवमहा असि मन्नादेवा नाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अद्यादेवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्योः आकृष्णैर्नरजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेना देवो जातिभुवनानि पश्यन्। हरिः ॐ नमस्ते रुद्र
रुद्रमन्यव उतोत इकवे नमः बाहुभ्याम् उत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिसन्ताभिचाकशीः जामिखुङ्गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रताङ्कुरुमा हिगुंसीः पुरुखं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथानः सर्वमि जगदयक्ष्मगुं सुमना असत्त अद्य वोचदधिवक्ता प्रथमो देव्योभिहक् अहिंश्च सर्वाञ्जं भयन् सर्वांश्च जातु धान्यो धराचिः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जीचैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहीड इमहि असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन् नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षा यमीढुखे अथोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्त्वमुभयो राज्ञूर्ज्याम ज्याश्च ते हस्त इकवः पराता भगवो वप विद्यन्धनुः कपर्दिनो विशल्यो बाणमा उत अनीशन्नस्य ज्या इकव आभुरस्य निखङ्गधिः जाते तिर्मीढुष्टमहस्ति बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनु हेतिरस्मान् वृणक्तु विश्वतः अथोज इकुधिस्तवारे अस्मन्निधेहितं अवतत्य धनुष्वगुं सहस्राक्षशति खुदि निषीज्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातता यधृष्णवि उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वनि मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनयि मान आयुखिमानो गोखुमानो अश्वीखुरीरिखः
मानो वीरान् रुद्रभामिनो वधीरे हाविक्मन्तः सदमित्वा हवामहि नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता यौखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्ते नानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो शद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनेभ्यो
विविदन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुं हतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्ठाय च नमो मीढुष्टमाय चिखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हियसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सौव्याय च प्रतिसर्ज्याय च नमो जाम्याय च क्षीम्याय च नमः श्लोक्याय च वसान्याय च नम ऊर्वर्ज्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नम आशुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च
नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादीयाय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो वीध्याय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय चावर्ख्याय च नमो वात्याय च रीक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रीवधाय च दूरेवधाय च नमो हन्त्री च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्ज्याय चावार्ज्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्याय च फेन्याय च नमः सीकत्याय च प्रवाज्याय च नमः किग्गुंशीलाय च क्षयणाय च नमः कपर्दिने च पुलस्ताय च नम इरिण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो रिधज्याय च निवेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च शूर्व्याय च नमः पर्णाय च पर्णसदाय च नम उद्गुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नम इखुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वहं किरीकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पति दरिद्रनीललोहित आसां प्रजानां मेघां पशूनामा भीर्मारोङ्मोचनः किञ्चनाममत्त इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समषद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवारुदस्य भेखजी तयानो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणक्तु परिस्त्वेखस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुह्वमीढ्वस्तौ कायतनयाय मृड
मीढुष्टमशिवतमशिवो नः सुमना भव परमी वृक्ष आयुधं निधाय कृतिं वसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहितनमस्ति अस्तु भगवः जास्ति सहस्रगुंहितयोन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रषु बाहुस्तव हितयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जीरुद्रा अधिभूम्यां तीखागुंसहस्रयोजनी वधन्वानि तन्मसि अस्मिन् महत्यर्णवीन्तरिक्षे भवा अधि तीखागुंसहस्रयोजनी वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसृताः तीखागुंसहस्रयोजनी वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः तीखागुंसहस्रयोजनी वधन्वानि तन्मसि जीवृक्षीकुशक्पिञ्जरा नीलग्रीवा विलोहिताः तीखागुंसहस्रयोजनी वधन्वानि तन्मसि जीभूतानामधिपतयो विशिखासः कपर्दिनः तीखागुंसहस्रयोजनी वधन्वानि तन्मसि जीपथां पतिरक्षय ऐलवृधा आयुर्जुधः तीखागुंसहस्रयोजनी वधन्वानि तन्मसि जीतीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः तीखागुंसहस्रयोजनी वधन्वानि तन्मसि जेन्नीखुबि विद्यन्ति पात्रे खुपिबतो जनान् तीखागुंसहस्रयोजनी वधन्वानि तन्मसि ज एतावन्तश्च भूया गुंसश्च दृशो रुद्रावितस्थिरे तीखागुंसहस्रयोजनी वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरेखमिघवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखाम्बात इघवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिघवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः
तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विग्मो जश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः। हरिः ॐ वयगुं सोमव्रती तव मनस्तनु खुबिभ्रतः प्रजावन्तः सचीमहि ईखति रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वा हैखति रुद्रभाग आखुस्ति पशुः अवरुद्रमदीमज्यवदीवन् त्र्यम्बकं जथानो वस्य सस्करद्यथानः श्रेयसस्करद्यथानो व्यवसाय खजमसि भीखजङ्गवी श्वाय पुरुखाय भीखजं सुखं मेखाय मेख्यै त्र्यम्बकं जजामहि सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहि सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः एतत्ते रुद्रावसन्ति न परो मुजवतोतिः अवततधन्वापिना कावसः कृत्तिवासा अहिगुं सन्नः शिवोतिः त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं यद्देवी खुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामा शिस्वदितिस्ते पिता नमस्ते अस्तु माहिगुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखा यशुप्रजास्त्वा यशुवीर्याय। हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासव्वांश्चाभियुग्वा च विक्षिपः स्वाहा
अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवञ्जक्ना सर्वमतस्नाभ्यामीशानमन्युना महादेवमन्तः पर्षव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठहनुः शिङ्गीनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौव्रतेन रुद्रं दौर्व्रते नेन्द्रं प्रक्रीडेन मरुतो बलेन साध्या प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जकृच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचि स्वाहा त्वचि स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसि स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा हरिः ॐ ऐं वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे
श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च मे आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जज्ञेन कल्पन्तां ऊजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे जज्ञेन कल्पन्तां ज्येष्ठं च मे आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जीमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे बरिखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्ञेन कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिह्यमानं च मे सूक्तं च मे सुकृतं च मे जज्ञेन कल्पन्तां ऋतं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवातुश्च मे दीर्घा युत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदीनं च मे जज्ञेन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मे जज्ञेन कल्पन्तां शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवीणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जज्ञेन कल्पन्तां ऊर्क् च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृखिश्च मे वृष्टिश्च मे जैत्रं
चम औद्भिद्यं च मे जज्ञेन कल्पन्तां रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे क्षुच्च मे जज्ञेन कल्पन्तां वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मरिधं च मरिधिश्च मे तृप्तं च मे तृप्तिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्तां व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामा काश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कल्पन्तां अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जज्ञेन कल्पन्तां अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जज्ञेन कल्पन्तां वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इत्या च मे गतिश्च मे जज्ञेन कल्पन्तां अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जज्ञेन कल्पन्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्ञेन कल्पन्तां पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जज्ञेन कल्पन्तां
अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंशुश्च मेऽन्तर्जामश्च म ऐन्द्रवा यवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जन्नेन कल्पन्ताम् श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभृच्च म आधवनीयश्च मे वेदिश्च मे बारेहिश्च मे बभृतश्च मे स्वगाकारश्च मे जज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दीतिश्च मे द्यौश्च मेऽङ्गुलयः शक्वरयो दिशश्च मे जज्ञेन कल्पन्ताम् व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे जज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्ञेन कल्पन्ताम् चतस्रश्च मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे
षच्चमे खर्त्रिगुं षच्चमे खर्त्रिगुं षच्चमे चत्वारिगुं षच्चमे चत्वारिगुं षच्चमे चतुश्चत्वारिगुं षच्चमे चतुश्चत्वारिगुं षच्चमे ष्टाचत्वारिगुं षच्चमे जज्ञेन कल्पन्ताम् त्रयविश्चमे त्रयवीचमे द्वितीयवार्चमे द्वितीयो हि च मे पञ्चाविश्चमे पञ्चावीचमे त्रिवत्सश्चमे त्रिवत्सा च मे तुर्यवार्चमे तुर्यो हि च मे जज्ञेन कल्पन्ताम् पष्ठवार्चमे पष्ठौ हि च म उक्षा च मे वशा च मरीखभश्च मे वेहश्च मे नड्वांश्च मे धेनुश्च मे जज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा निमुग्धाय स्वाहा मुग्धाय वै नगुंशीनाय स्वाहा विनगुंशीन आन्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धीपतये स्वाहा प्रजापतये स्वाहा इयन्तीरान्मित्राद्यजन्ता सिजमन ऊर्जे त्वा वृष्टि त्वा प्रजानां त्वा धीपत्याय आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुजज्ञेन कल्पता गुंश्रोत्रं जज्ञेन कल्पतां वाग्जज्ञेन कल्पतां मनु जज्ञेन कल्पतामात्मा जज्ञेन कल्पतां ब्रह्मा जज्ञेन कल्पतां ज्योतिर्जज्ञेन कल्पता गुंस्वर्जज्ञेन कल्पतां पृष्ठं जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पताम् स्तोमश्च जजुश्च ऋक् साम च बृहचरतन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा हरिः ओम।